ओम नमो नारायणाष्टाक्षरमाहात्म्यम्। श्रीशुक उवाच किं जपन्मुच्यते तात सततं विष्णुतत्परः संसारदुःखा सर्वेषां हिताय वद मे पितः। व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमम् यं जपन्मुच्यते मर्त्यो जन्म संसार बन्धनात्। रथपुण्डरीकमध्यस्थं शङ्खचक्र गदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्याज्जपं द्विजः। एकान्ते निर्जनस्थाने विष्णुवर्गे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै। अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं। छन्दस्य देवी गायत्री परमात्मा च देवता। शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते। मोंकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते। राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते। णाकारमञ्जनाभं तु यकारं बहुवर्णकम्। भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः। वेदानां प्रणवेनैश्च सिद्धो मन्त्र सनातनः। सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः। एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापैः प्रमुच्यते। एष एव परो मन्त्र एष एव परं तपः। एष एव परो मोक्ष एष स्वर्ग उदाहृतः। सर्ववेदरहस्येभ्यः सार एष समुद्धृतः। विष्णुना वैष्णवानां हि हिताय मनुजां पुरा। एवं ज्ञात्वा ततो विप्रो ह्रष्टाक्षरमिमं स्मरेत्। स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये। जपेदाने च होमे च गमने ध्यानपवरवसु। जपेन्नारायणं मन्त्रं कर्मपूर्वे परे तथा। जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः। मासे मासे तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः। स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतं। स गच्छेत् परमं देवं नारायणमनामयम्। गन्धपुष्पादिभिर्विष्णु मनेनाराध्य यो जपेत्। महापातकयुक्तोऽपि मुच्यते नात्र संशयः। हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत्। सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं। प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति। द्वितीयेन तु लक्ष्येण मनुसिद्धिम् अवाप्नुयात्। तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात्। चतुर्थेन तु लक्ष्येण हरे सामीप्यमाप्नुयात्। पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात्। तथा षष्ठेन लक्ष्येण भवेद् विष्णु स्थिरा मतिः। सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते। अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति। स्वस्वधर्म समायुक्तो जपं कुर्यात् द्विजोत्तमः। एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतीन्द्रितः। दुःस्वप्नासुरपैशाच उर्गा ब्रह्मराक्षसः। जापिनं नोपसर्पन्ति चौरशूद्रादयस्तथा। एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढवतः। जपेन्नारायणं मन्त्रे
मेतन्मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च दैवतम् गुह्यानां परमं गुह्य मूङ्काराद्याक्षराष्टकम् आयुष्यं धनपुत्रास्य पशून् विद्यां महाध्यसः धर्मार्थकाममोक्षास्य लभते च जपन्नरः एतत् सत्यं च धर्मं च वेदश्रुतिनिदर्शनात् एतत् सिद्धिकरं निर्णाम मन्त्ररूपं न संशयः ऋषयः पितरो देवा सिद्धास्त्वसुरराक्षसा ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तरविधानतः अन्तकाले जपेन्नेति तद्विष्णोः परं पदम् भूर्त्वोर्ध्वबाहुरध्याहं सत्यपूर्वं ब्रवीम्यहम् हे पुत्र शिष्या शृणुत न मन्त्रोष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यमुच्चित्यप्यभुजमुच्यते वेदाच्छात्रं परं नास्ति न देवः केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनम् जप पुत्र महाबुद्धे यदि सिद्धिमभीप्स्यसि किं जपन्मुच्यते तात सततं विष्णु तत्परः संसार दुःख सर्वेषां हिताय वद मे पितः व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमम् यं जपन्मुच्यते मर्त्यो जन्म संसार बन्धनात् रथपुण्डरीकमध्यस्थं शङ्खचक्र गदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्यात् जपं द्विजः एकान्ते निर्जनस्थाने विष्णुवर्गे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं छन्दस्य देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मूंकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारं अंजनाभं तु यकारं बहुवर्णकं भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैश्च सिद्धो मंत्र सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापैः प्रमुच्यते एष एव परो मन्त्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः सर्ववेदरहस्येभ्यः सार एष समुद्धृतः विष्णुना वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो ह्रष्टाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये जपेदाने च होमे च गमने ध्यानपवरवसु जपेन्नारायणं मन्त्रं कर्म पूर्वे परे तथा जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासे मासे तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतं
स गच्छेत् परमं देवं नारायणमनामयं गन्धपुष्पादिभिर्विष्णु मनेनाराध्य यो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिम् अवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरे सामीप्यमाप्नुयात् पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद् विष्णु स्थिरा मतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति स्वस्वधर्म समायुक्तो जपं कुर्यात् द्विजोत्तमः एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतीन्द्रितः दुःस्वप्नासुरपैशाच उर्गा ब्रह्मराक्षसः जापिनं नोपसर्पन्ति चौरशूद्रादयस्तथा एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढवतः जपेन्नारायणं मन्त्रे मेतन्मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च दैवतं गुह्यानां परमं गुह्य मूङ्काराद्याक्षराष्टकम् आयुष्यं धनपुत्रस्य पशून् विद्यां महाध्यसः धर्मार्थकाममोक्षास्य लभते च जपन्नरः एतत् सत्यं च धर्मं च वेदश्रुति निदर्शनात् एतत् सिद्धिकरं निर्णाम मंत्ररूपं न संशयः ऋषयः पितरो देवा सिद्धास्त्वसुरराक्षसा ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तरविधानतः अंतकाले जपेन्नेति तद्विष्णोः परं पदम् भूर्त्वोर्ध्वबाहुरध्याहं सत्यपूर्वं ब्रवीम्यहम् हे पुत्र शिष्या शृणुत न मन्त्रोष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यमुतचित्यप्यभुजमुच्यते वेदाच्छात्रं परं नास्ति न देवः केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनम् जप पुत्र महाबुद्धे यदि सिद्धिमभीप्स्यसि इं जपन्मुच्यते तात सततं विष्णु तत्परः संसार दुःखात् सर्वेषां हिताय वद मे पितः व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमम् यं जपन्मुच्यते मर्त्यो जन्म संसार बन्धनात् रथपुण्डरीकमध्यस्थं शङ्खचक्र गदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्यात् जपं द्विजः एकान्ते निर्जनस्थाने विष्णुवर्गे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं छन्दस्य देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मूंकारं वर्णतः कृष्णं
नाकारं रक्तमुच्यते राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारमञ्जनाभं तु यकारं बहुवर्णकं भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैश्च सिद्धो मन्त्र सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापैः प्रमुच्यते एष एव परो मन्त्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः सर्ववेदरहस्येभ्यः सार एष समुद्धृतः विष्णुना वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो ह्रष्टाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये जपेदाने च होमे च गमने ध्यानपवरवसु जपेन्नारायणं मन्त्रं कर्मपूर्वे परे तथा जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासे मासे तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतं स गच्छेत् परमं देवं नारायणमनामयं गन्धपुष्पादिभिर्विष्णु मनेनाराध्य जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिम् अवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरे सामीप्यमाप्नुयात् पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद् विष्णु स्थिरा मतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति स्वस्वधर्म समायुक्तो जपं कुर्यात् द्विजोत्तमः एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतीन्द्रितः दुःस्वप्नासुरपैशाच उर्गा ब्रह्मराक्षसः जापिनं नोपसर्पन्ति चौरशूद्राधयस्तथा एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढवतः जपेन्नारायणं मन्त्रे मेतन्मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च दैवतं गुह्यानां परमं गुह्य मूङ्काराद्याक्षराष्टकम् आयुष्यं धनपुत्रस्य पशून् विद्यां महाध्यसः धर्मार्थकाममोक्षास्य लभते च जपन्नरः एतत् सत्यं च धर्मं च वेदश्रुतिनिदर्शनात् एतत् सिद्धिकरं निर्णां मन्त्ररूपं न संशयः ऋषयः पितरो देवा सिद्धास्त्वसुरराक्षसा ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तरविधानतः अंतकाले जपेन्नेति तद्विष्णोः परं पदं भूर्त्वोर्ध्वबाहुरध्याहं सत्यपूर्वं ब्रवीम्यहं हे पुत्र शिष्या शृणुत न मन्त्रोष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यमुतचित्यप्यभुजमुच्यते
वेदाच्छात्रं परं नास्ति न देवः केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनं जप पुत्र महाबुद्धे यदि सिद्धिमभीप्स्यसि इं जपन्मुच्यते तात सततं विष्णु तत्परः संसार दुःख सर्वेषां हिताय वद मे पितः। व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमं यं जपन्मुच्यते मर्त्यो जन्म संसार बन्धनात् रथपुण्डरीकमध्यस्थं शङ्खचक्र गदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्यात् जपं द्विजः एकान्ते निर्जनस्थाने विष्णुवर्गे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं छन्दस्य देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोंकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारं अञ्जनाभं तु यकारं बहुवर्णकं भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैश्च सिद्धो मन्त्र सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापैः प्रमुच्यते एष एव परो मन्त्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः सर्ववेदरहस्येभ्यः सार एष समुद्धृतः विष्णुना वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो ह्रष्टाक्षरमिमं स्मरेत् स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये जपेदाने च होमे च गमने ध्यानपवरवसु जपेन्नारायणं मन्त्रं कर्म पूर्वे परे तथा जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासे मासे तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतं स गच्छेत् परमं देवं नारायणमनामयं गन्धपुष्पादिभिर्विष्णु मनेनाराध्य यो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिम् अवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरे सामीप्यमाप्नुयात् पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद् विष्णु स्थिरा मतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति
स्वस्वधर्म समायुक्तो जपं कुर्यात् द्विजोत्तमः एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतीन्द्रितः दुःस्वप्नासुरपैशाच उरगा ब्रह्मराक्षसः जापिनं नोपसर्पन्ति चौरशूद्राधयस्तथा एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढवतः जपेन्नारायणं मन्त्रे मेतन्मृत्युभयापहम् मन्त्राणां परमो मन्त्रो देवतानां च दैवतम् गुह्यानां परमं गुह्य मूङ्काराद्याक्षराष्टकम् आयुष्यं धनपुत्रस्य पशून् विद्यां महाध्यसः धर्मार्थकाममोक्षास्य लभते च जपन्नरः एतत् सत्यं च धर्मं च वेदश्रुतिनिदर्शनात् एतत् सिद्धिकरं निर्णां मन्त्ररूपं न संशयः ऋषयः पितरो देवा सिद्धास्त्वसुरराक्षसा ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तरविधानतः अन्तकाले जपेन्नेति तद्विष्णोः परं पदम् भूर्त्वोर्ध्वबाहुरध्याहं सत्यपूर्वं ब्रवीम्यहम् हे पुत्र शिष्या शृणुत न मन्त्रोष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यमुच्चित्यप्यभुजमुच्यते वेदाच्छात्रं परं नास्ति न देवः केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनं जप पुत्र महाबुद्धे यदि सिद्धिमभीप्स्यसि इं जपन्मुच्यते तात सततं विष्णु तत्परः संसार दुःखात् सर्वेषां हिताय वद मे पितः व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मन्त्राणां मन्त्रमुत्तमं यं जपन्मुच्यते मर्त्यो जन्म संसार बन्धनात् रथपुण्डरीकमध्यस्थं शङ्खचक्र गदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्यात् जपं द्विजः एकान्ते निर्जनस्थाने विष्णुवर्गे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायणः स्वयं छन्दस्य देवी गायत्री परमात्मा च देवता शुक्लवर्णं च ओंकारं नकारं रक्तमुच्यते मोंकारं वर्णतः कृष्णं नाकारं रक्तमुच्यते राकारं कुङ्कुमाभं तु यकारं पीतमुच्यते णाकारमञ्जनाभं तु यकारं बहुवर्णकम् भक्तानां जपतां तात स्वर्गमोक्षफलप्रदः वेदानां प्रणवेनैश्च सिद्धो मन्त्र सनातनः सर्वपापहरः श्रीमान् सर्वमन्त्रेषु चोत्तमः एनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापैः प्रमुच्यते एष एव परो मन्त्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्ग उदाहृतः सर्ववेदरहस्येभ्यः सार एष समुद्धृतः विष्णुना वैष्णवानां हि हिताय मनुजां पुरा एवं ज्ञात्वा ततो विप्रो ह्रष्टाक्षरमिमं स्मरेत्
स्नात्वा शुचिः शुचो देशे जपेत् पापविशुद्धये जपेदाने च होमे च गमने ध्यानपवरवसु जपेन्नारायणं मन्त्रं कर्म पूर्वे परे तथा जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः मासि मासे तु द्वादश्यां विष्णुभक्तो द्विजोत्तमः स्नात्वा शुचिर्जपेद्यस्तु नमो नारायणं सतं स गच्छेत् परमं देवं नारायणमनामयं गन्धपुष्पादिभिर्विष्णु मनेनाराध्य यो जपेत् महापातकयुक्तोऽपि मुच्यते नात्र संशयः हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति द्वितीयेन तु लक्ष्येण मनुसिद्धिम् अवाप्नुयात् तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात् चतुर्थेन तु लक्ष्येण हरे सामीप्यमाप्नुयात् पंचमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात् तथा षष्ठेन लक्ष्येण भवेद् विष्णु स्थिरा मतिः सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति स्वस्वधर्म समायुक्तो जपं कुर्यात् द्विजोत्तमः एतत् सिद्धिकरं मन्त्रमष्टाक्षरमतीन्द्रितः दुःस्वप्नासुरपैशाच उर्गा ब्रह्मराक्षसः जापिनं नोपसर्पन्ति चौरशूद्राधयस्तथा एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढवतः जपेन्नारायणं मन्त्रे मेतन्मृत्युभयापहं मन्त्राणां परमो मन्त्रो देवतानां च दैवतं गुह्यानां परमं गुह्य मूङ्काराद्याक्षराष्टकम् आयुष्यं धनपुत्रस्य पशून् विद्यां महाध्यसः धर्मार्थकाममोक्षास्य लभते च जपन्नरः एतत् सत्यं च धर्मं च वेदश्रुति निदर्शनात् एतत् सिद्धिकरं निर्णां मन्त्ररूपं न संशयः ऋषयः पितरो देवा सिद्धास्त्वसुरराक्षसा ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तर्विधानतः अन्तकाले जपेन्नेति तद्विष्णोः परं पदं भूर्त्वोर्ध्वबाहुरध्याहं सत्यपूर्वं ब्रवीम्यहम् हे पुत्र शिष्या शृणुत न मन्त्रोष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यमुच्यते वेदाच्छात्रं परं नास्ति न देवः केशवात् परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदं कथाश्च विविधा प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनं जप पुत्र महाबुद्धे यदि सिद्धिमभीप्स्यसि इदं स्तवं व्यासमुखातु निःसृतं सन्ध्यात्रये ये पुरुषा पठन्ति ते द्योतपाण्डुरपटा इव राजहंसा संसारसागरमपेतभयास्तरन्ति श्रीनरसिंहपुराणे अष्टाक्षरमाहात्म्यं श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः।